मालां दधानेकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं यन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं नमस्सभायै सर्वेभ्यः प्रणामाः स्वागतम्। महर्षि सान्दीपनी राष्ट्रीय वेदविद्या प्रतिष्ठानम् इत्यस्याः संस्थायाः अनुदानेन संस्कृतपरिषदा आयोज्यमानायां वेदविज्ञानशतव्याख्यानसममालिकायाम् अद्य पञ्चसप्ततितमं व्याख्यानं विद्यते। अद्यतनविषयः वर्तते मध्वभाष्यानुसारं श्रीमद्भगवद्गीतायाः वैशिष्ट्यम् इति। तो हि उच्यते आचार्यैः आजीवितं त्रयस्सेव्याः वेदान्तो गुरुरीश्वरः इति। अतः त्रयः विषयाः अवश्यं सेवनीयाः आजीवितं जीवनपर्यन्तम् इति। तत्र वेदान्तशास्त्रम् एवं वेदान्तः गुरुरीश्वरः, गुरुः एवं ईश्वरः, एते त्रयः अवश्यं सेवनीयाः इति तत्र आर्योक्तिः वर्तते। एवं प्रकारेण तो हि आबाल्यात् मन्त्रालयस्थ राघवेन्द्रमठे द्वैतवेदान्तशास्त्रम् अधीत्य तत्र अधीत्य इदानीं तस्मिन् कर्मणि तस्मिन् शोधकर्मणि रतः विद्यते श्रीमान् बी प्रदीप कुमार महोदयाः। अद्य मध्वभाष्यानुसारं यतोहि भगवद्गीतायाः अनेके भाष्यग्रन्थाः विद्यन्ते, 30 भाष्यग्रन्थाः। तेषु आचार्यत्रयस्य भाष्यत्रयम् अत्यन्तं सुप्रसिद्धं वर्तते। शाङ्कर एवं रामानुज मध्व भाष्यग्रन्थाः अत्यन्तं सुप्रसिद्धाः वर्तन्ते। तत्र मध्वभाष्यानुसारं श्रीमद्भगवद्गीतायाः वैशिष्ट्यं कथं वर्तते, मध्वभाष्या नाम मध्वाचार्याणां भाष्यसरणिः कथं विद्यते इत्यादि विषयान् उद्दिश्य अस्मान् उद्बोधयितुम् अत्र अन्तर्जालपटले समुपस्थिताः संस्कृतपरिषद् आह्वानम् अङ्गीकृत्य समुपस्थिताः वर्तन्ते श्रीमान् बी प्रदीप कुमार महोदयः। तेभ्यः संस्कृतपरिषत् पक्षतः स्वागतं व्याहरामि। महोदय, भवद्भ्यः स्वागतम्। एवमेव अद्यतन सभायाम् उपस्थितेभ्यः सर्वेभ्यः स्वागतं व्याहरामि। अस्माकं निदेशकवर्याः मध्ये प्रविशन्ति, मार्गे अस्ति, मध्ये प्रविशन्ति। महोदय, प्रारम्भं कुर्वन्तु। आम्, नमस्कारः। शुद्धानन्दोरसंविद्युति बलबहुलौदार्यवीर्यादिदेहं चिन्तासन्तापलेपोद्भवमृतिमुखराशेषदोषातिदूरं सद्भिर्वैराग्यभक्तिश्रुतिमतिनियतध्यानविज्ञानयोगात् गम्यं वन्दे मुकुन्दाभिधममलमलं ब्रह्मवेदान्तवेद्यं पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामधेनवे। श्रीगुरुभ्यो नमः। अद्य अत्र अन्तर्जाले उपस्थितेभ्यः मज्ज्येष्ठेभ्यः मद्गुरुभ्यः गुरुकल्पेभ्यः विहृद्भ्यश्च अभिनन्दनानि समर्प्य नमस्कारांश्च समर्प्य अहं मम विषयं प्रस्तोतुम् इच्छामि। मत्कृते दत्तः विषयः मध्वभाष्यरीत्या गीतायाः वैशिष्ट्यप्रतिपादनम् इति। तत्र महोदयैः यथा उक्तं, भगवद्गीतायाः वैशिष्ट्यं सर्वेपि जानन्ति एव। यतः अधुना दर्शनानि इति यानि कथ्यन्ते लोके, तानि सर्वाण्यपि दर्शनानि त्रयमधिकृत्य तिष्ठन्ति। ब्रह्मसूत्रम्, उपनिषदः एवं भगवद्गीताम् इति। एतत् त्रयमेव प्रस्थानत्रयम् इत्यपि कथयन्ति। तेनैव नाम्ना एते त्रयः अपि ग्रन्थाः प्रसिद्धाः सन्ति लोके। अत्र भगवद्गीतायाः विषये यत्किञ्चिदेव वक्तुमिच्छामि। भगवद्गीता तु जगन्मान्यः एकः अमरः ग्रन्थः इति वक्तुं शक्यते। भगवन्तं ये भक्ताः अङ्गीकुर्वन्ति तेषाम् अत्यन्तं प्रियतमः ग्रन्थः अस्ति गीताग्रन्थः।
शरीरतः अल्पः चेदपि विषयतः बहु विस्तृतः अयं ग्रन्थः। यतः महाभारते अयं ग्रन्थः विद्यते। महाभारत अन्तर्गतः एव अयं गीताग्रन्थः। महाभारतस्य भीष्मपर्वणि 25 अध्यायतः आरभ्य 42 अध्यायपर्यन्तमपि ये 18 अध्यायाः सन्ति तेषामेव गीता इति नाम वर्तते। महाभारतस्य तु वैशिष्ट्यं सर्वेपि जानीमः। यतः महाभारतं वेदव्यासः रचितवान्, पुराणानि वेदमपि व्यासः इत्येवं सर्वमपि जानीमः। परन्तु महाभारतस्य एकः विशेषः अस्ति, यदि हास्ति तदन्यत्र, यन्ने हास्ति न तत् क्वचित् इति। नाम इतोपि अन्यदेकं वर्तते वाक्यं, वेदादपि उत्तमं चक्रे महाभारतपञ्चमम्। नाम वेदेपि यत् नोक्तं तत्सर्वमपि महाभारते उक्तं वर्तते इति महाभारतस्य पञ्चमवेदः इति नाम दत्तवन्तः। अत एव इदं वाक्यमपि तत्र सम्भवितुमर्हति। यदि हास्ति तदन्यत्र, यन्ने हास्ति न तत् क्वचित्। भारते यदस्ति तदेव अन्यत्र अस्ति, यदन्यत्र नास्ति तद् भारते कुत्रापि न भवत्येव। भारते यन्न भवति तत् अन्यत्र न भवत्येव इति। अत एव अस्य पञ्चमवेदः इति नाम। तावदेव नास्ति, वेदव्यासः रचितवान् इत्यतः, कृष्णद्वैपायनः रचितवान् इत्यतः अस्य कार्ष्ण्यवेदः इत्यपि वर्तते। एवं वेदस्य शिरोरूपेण विलसन्ति उपनिषदः। तद्वदेव महाभारतस्य शिरोमणिवत् शोभते इयं गीता। अतः गीतायाः उपनिषत् इत्यपि नाम वर्तते। अत एव सर्वत्र एवम् अध्यायस्य अन्ते गीतासु उपनिषत्सु इति। तत्र उपनिषद्रूपा गीता इति वर्तते, परन्तु उपनिषत्सु इति बहुवचनं कथं नाम, ये अष्टोत्तरशतम् उपनिषदः वर्तन्ते तेषां सर्वेषामपि सारम् अत्रैव व्यवस्थितं वर्तते इति कृत्वा उपनिषत्सु इति तत्र बहुवचनप्रयोगः युज्यते इति भाष्यकाराः वदन्ति। एवम् अर्थस्य दृष्ट्या महाभारतस्य अन्यदपि वैशिष्ट्यं वर्तते। यतः शास्त्रेषु एवम् उक्तिः वर्तते, त्रयोऽर्थाः सर्ववेदेषु, दशार्थाः सर्वभारते, विष्णोः सहस्रनामापि निरन्तरशतार्थकम् इति। सर्वेषामपि वेदानां त्रयः अर्थाः भवन्ति। महाभारतस्य तु दशार्थाः सन्ति। विष्णुसहस्रनामापि महाभारतान्तर्गतमेव वर्तते। तस्यापि स्तोत्रस्य शतमर्थाः सन्ति इति। तत्र मध्वाचार्याः एतत् सर्वमपि अवगच्छन्ति इति तेषां चरितामृतकथने वयं द्रष्टुं शक्नुमः। यतः तेषां सञ्चारसमये ये केचन पण्डिताः तान् प्रति एवं वदन्ति, यदि पूर्णप्रज्ञः इति भवान् कथयति तर्हि पूर्णप्रज्ञत्वं कथं सिद्ध्यति, सर्वमपि यदि भवान् जानाति तदा। अतः भारतस्य दशार्थान् भवान् जानाति वा, सहस्रनाम्नः शतार्थान् जानाति वा इत्येवं पृष्टे सति शतार्थानपि मध्वाचार्यः उक्तवान् इति श्रूयते। यथा स्यात् तथेत्थमपि सम्भवितार्थस्य ततां श्रुतिषु वित्तदशार्थं भारतं ननु शतार्थमपि स्यात् वैष्णवं पदसहस्रतयं हि इति। अतः तत्रापि एतत् सर्वमपि जानाति मध्वाचार्यः इति तस्य पूर्णप्रज्ञत्वं तेन सुष्ठु अवगच्छामः। किञ्च गीतायाः विषये एका प्रसिद्धा उक्तिरस्ति, सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महते। सर्वाः उपनिषदः एव गावः, श्रीकृष्णः एव दोहकः, अर्जुनः एव वत्सः, एवं गीतामृतमेव क्षीरं सर्वेभ्यः सज्जनेभ्यः दत्तं वर्तते। एवं पदशः अर्थं वयं जानीमः, परन्तु अत्र आन्तरिकार्थः अन्यः वर्तते। देहस्य पोषणाय आवश्यकाः सकलाः अंशाः अपि क्षीरे भवितुमर्हन्ति, गोः क्षीरे एव भवितुमर्हन्ति। तद्वत्
जीवस्य पोषणाय ये ये अंशाः अपेक्षन्ते ते सर्वेपि अंशाः ते सर्वेपि विचाराः गीतायाम् अन्तर्निहिताः सन्ति इत्यपि अयं श्लोकः कथयति। अस्य अयमपि अर्थः वर्तते, अर्जुनः नरः भवति, श्रीकृष्णः नारायणः भवति। अतः नारायणः अर्जुनं नाम अर्जुनरूपं नरं पुरस्कृत्य पुरतः स्थापयित्वा सर्वानपि ज्ञानं बोधयामास इति ज्ञानसन्देशं दत्तवान् इति ज्ञातुं शक्नुमः। इतोपि गीतायाः विषये महाभारते एव एकत्र एवमस्ति, गीता गंगा गायत्री तथा गोविन्दः इति चतुष्कं यः हृदये स्थापयति तस्य पुनर्जन्म न भवति। अत्र चतुर्ष्वपि आद्यं स्थानं गीतायाः कृते दत्तमस्ति। तेनापि वयम् अवगन्तुं शक्नुमः गीतायाः वैशिष्ट्यं कीदृशम् इति। एवञ्च भगवद्गीतायाम् 18 अध्यायाः वर्तन्ते, 700 श्लोकाः वर्तन्ते। तेषाम् अध्यायानां नामानि एवं वर्तन्ते: अर्जुनविषादयोगः, साङ्ख्ययोगः, कर्मयोगः, ज्ञानयोगः, संन्यासयोगः, आत्मसंयमयोगः इत्यादिरूपेण मोक्षसंन्यासयोगपर्यन्तमपि 18 अध्यायाः सन्ति। अत्र प्रत्येकस्मिन् भाष्ये एतेषाम् अध्यायानां नामानि भिन्नानि भिन्नानि एव दृश्यन्ते। उदाहरणार्थं पश्यामः, षष्ठाध्यायस्य आत्मसंयमयोगः इति वयं सर्वेपि जानीमः नाम, परन्तु महाभारते अस्य ध्यानयोगः इति नाम दत्तं, शाङ्करभाष्ये तु अभ्यासयोगः इति दत्तं, रामानुजानां भाष्ये तु योगाभ्यासयोगः इति वक्तम्। एवं विभिन्नेषु भाष्येषु विविधनामानि सन्ति एतेषाम् अध्याये। तथैव अष्टमाध्यायस्य नाम वयं जानीमः अक्षरब्रह्मयोगः इति, परन्तु विविधभाष्येषु विविधनामानि सन्ति, यथा तारकब्रह्मयोगः, ब्रह्माक्षरनिर्देशयोगः, अक्षरब्रह्मयोगः, धारणायोगः, महापुरुषयोगः, अभ्यासयोगः इत्यादिरूपेण बहूनि नामानि दत्तानि सन्ति। एवं एतेषां नाम्नां मुख्य उद्देश्यमेवं वर्तते, तस्मिन् तस्मिन् अध्याये कः विषयः प्रतिपाद्यते तस्य विषयस्य सारं संगृह्य अयं विषयः अत्र प्रस्तूयते इति वक्तुमेव तेषां नामानि एवं दीयन्ते। अन्ये च केचन वदन्ति अध्यात्मज्ञानसम्पादनार्थम् अवश्यं विषादः अपेक्षते एव, अत एव प्रथमम् अर्जुनस्य विषादयोगः इत्यस्ति। परन्तु एवं नास्ति, ज्ञानसम्पादनाय विषादः नापेक्षते, परन्तु इच्छा अपेक्षते। तत् पश्चात् भगवद्भक्तिः, तेन च ज्ञानं भवति इति अवगन्तुं शक्नुमः। किञ्च भगवद्गीतां भागत्रयेण विभक्तवन्तः अस्माकम् आचार्याः। कथं नाम, प्रथमषट्कं, द्वितीयषट्कं, तृतीयषट्कम् इति। प्रथमषट्के तत्त्वज्ञानस्य उपायभूतं कर्मयोगं निरूपयन्ति, द्वितीयषट्के मोक्षसाधनाय तत्त्वज्ञानं तस्य स्वरूपं च निरूपयन्ति, तृतीयषट्के एतयोः द्वयोः अपि समर्थनं कुर्वन्ति इति गीतायाः सामान्यतया परिचयं कर्तुं शक्नुमः। तादृश्याः गीतायाः उपरि मध्वाचार्यः, ते तु मध्वाचार्याः 37 ग्रन्थान् रचयामास। अत एव तस्य विषये एवमुक्तिः वर्तते, 37 तत्र प्रप्रथमं यः ग्रन्थः आचार्येण लिखितः स एव भवति गीताभाष्यम्। ततः पूर्वम् अम्बरगङ्गाचुम्बितपाद इत्यादिकं, कन्दुकस्तुतिः इत्यादि उक्तं चेदपि शास्त्रग्रन्थेषु प्रप्रथमम् एनमेव ग्रन्थं लिखितवान् आचार्यः इति द्रष्टुं शक्नुमः। यथा अणुमध्वचरिते एवम् एकः श्लोकः दृश्यते: गीता अभाष्यं विधायादौ दृष्ट्वा च बदरीतटे वेदव्यासस्य चादेशात् सूत्रभाष्यमथाकरोत् इति। नाम प्रथमं बदरीक्षेत्रं गत्वा तत्र गीताभाष्यं विधाय वेदव्यासाय समर्पयत्। तत्पश्चात् वेदव्यासस्य आदेशात् ब्रह्मसूत्रस्य भाष्यं रचयामास इति। एवम् अन्यत्रापि ग्रन्थमालिकास्तोत्रे एवमस्ति: गीता अभाष्यं विधायादौ
प्रथमं तुष्टिदं हरेः। प्रथमं गीताभाष्यमेव लिखितवान् आचार्यः। तच्च गीताभाष्यं हरेः तुष्टिदमस्ति। हरेः तुष्टिदं न वा इति वयं कथं जानीमः इति चेत् अस्य ग्रन्थस्य मङ्गलाचरणविषये एवं श्रूयते। यदा नारायणाय आचार्यः समर्पयत् तदा मङ्गलश्लोकः एवमासीत्। देवं नारायणं नत्वा सर्वदोषविवर्जितं परिपूर्णं गुरूंश्च आन् गीतार्थं वक्ष्यामि शक्तितः इत्यासीत्। नाम तत्र गीतार्थं शक्तितः वक्ष्यामि इति यत्र आसीत् तत्र वेदव्यासः स्वयं कथयति, तव शक्त्यनुसारम् अत्र विवरणं नास्ति, किन्तु तव शक्तेः लेशानुसारम् अत्र विवरणमस्ति, अतः शक्तितः इति पदं निष्कास्य लेशतः इति पदं योजय इति वेदव्यासः एव आदिदेशः इति श्रूयते। तत्पश्चादेव इदानीं ग्रन्थेषु उपलभ्यते देवं नारायणं नत्वा सर्वदोषविवर्जितं परिपूर्णं गुरुश्चान्गीतार्थं वक्ष्यामि लेशतः। अतः वेदव्यासः एव अमुं गीताभाष्यग्रन्थम् एतादृशं परिवर्तनं कृत्वा प्रशंसां कृतवान् इत्यतः अस्य ग्रन्थस्य वैशिष्ट्यं वयं ज्ञातुं शक्नुमः। इदं गीताभाष्यं गीतायाः समग्रं भाष्यं वर्तते। यतः मध्वाचार्यः ऋग्भाष्यं लिखितवान्, परन्तु केषाञ्चन ऋचामेव भाष्यं वर्तते, परन्तु इदं गीताभाष्यं समग्रगीतायाः भाष्यरूपं वर्तते। तत्र आरम्भे महाभारतस्य महत्त्वम् अनेकप्रमाणैः संस्थाप्य किमर्थं महाभारतं रचितवान् वेदव्यासः इत्यपि उक्त्वा महाभारतस्य महत्त्वं वाक्यद्वयेन प्रतिपादितवान् आचार्यः। कथं नाम सर्ववेदार्थ उपबृंहितां, नाम सर्वमपि वेदार्थम् अन्तर्निहितमस्ति, वेदार्थः अन्तर्निहितः अस्ति अस्यां महाभारतसंहितायाम्। किञ्च तदनुक्त केवल ईश्वरज्ञानदृष्टार्थयुक्ताम्, नाम तदनुक्त वेदानुक्त, वेदे यदनुक्तं वर्तते केवलम् ईश्वरज्ञानस्यैव विषयः यः भवति तादृशं विषयमपि भारते सङ्गृह्य लिखितवान् वेदव्यासः इति केवलं स्ववचनैः नास्ति, परन्तु नारदपुराण उपनारदीय नारायणाक्षाक्षरकल्प स्कान्दपुराणादिवचनानि प्रमाणानि दत्त्वा एवं निरूपयामास भाष्यकारः। पश्चात् एवम् उपोद्घाते अन्तिमवाक्यम् एवं वर्तते, सर्वभारतार्थसङ्ग्रहां वासुदेवार्जुनसंवादरूपां भारतपारिजातमधुभूतां गीताम् उपनिबन्ध। एषा गीता कीदृशी नाम सर्वभारतार्थसङ्ग्रहां, भारतस्य यः अर्थः वर्तते तस्य सर्वस्यापि अर्थस्य सङ्ग्रहरूपा वर्तते इयं गीता। वासुदेवार्जुनसंवादरूपां, वासुदेव नाम श्रीकृष्णस्य अर्जुनस्य संवादरूपा अस्ति। महाभारतपारिजातमधुभूताम्, अत्र अस्ति विशेषः, महाभारतं पारिजात एव वर्तते, तत्र मध्ये यद् मधु भवति तदेव गीता इति। एतादृशं सुन्दरं वर्णनम् अन्येषु भाष्येषु प्रायः न पश्यामः। एवं गीतायाः महत्त्वम् उक्त्वा तत्र तत्र स्वभाष्ये अत्यन्तम् अपूर्वान् विषयान् वदति भाष्यकारः। तत्र केषाञ्चन विषयाणां स्वरूपं प्रारूपं च पश्यामः। उदाहरणार्थम् अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिताः इति। अस्य एवमर्थः दृश्यते, यद्यपि भवान् शोचितुं नार्हः परन्तु शोचमानः वर्तते, प्रज्ञावादांश्च भाषसे, नाम बुद्धिमन्तः यथा भाषन्ते तद्वत् भाषसे, परन्तु पण्डिताः प्राणिनां गतप्राणिनां विषये च न शोचन्ति इति अत्र अर्थः दृश्यते। परन्तु अत्र व्याहतिरेव दृश्यते खलु, यतः
हे अर्जुन भवान् प्रज्ञावादान् नाम ज्ञानिनः यथा वादः भवति तद्वत् वादं कुर्वन्नस्ति किमिति दृष्ट्वेवं स्वजनं पार्थ इति। नाम सर्वानपि दृष्ट्वा बन्धुजनान् तत्र तेषां हननेन पापमागच्छति पुण्यमागच्छति इत्येवं रूपेण बुद्धिमन्तः यथा भाषन्ते तद्वत् भाषमाणः अस्ति। परन्तु पंडिताः ज्ञानिनः एवं न वदन्ति। ज्ञानिवत् भाषमाणः अस्ति परन्तु ज्ञानिनः एवं न वदन्ति। तर्हि कथम् एतत् युज्यते नाम प्रज्ञावाद इति शब्दस्य विशेषः एकः अर्थः वर्तते। शाङ्करभाष्ये तु बुद्धिं मौढ्यं च दर्शयति अर्जुनः। प्रज्ञावादः नाम मूढवादः इत्यपि तत्र उक्तमस्ति। स्वीये एवं पूर्णप्रज्ञभाष्ये तु एवम् अस्ति, स्वमनीषया उक्तवचनानि नाम तव इच्छया एवं वचनानि भाषमाणः अस्ति परन्तु पंडिताः एवं न वदन्ति एवं न शोचन्त्यपि। एवं बहु स्वारस्यकरम् अर्थं वदन्ति भाष्ये अस्मिन्। अनन्तरं यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः इति द्वितीयाध्याये 24 श्लोकः। तत्र यामिमां पुष्पितां वाचं प्रवदन्ति अविपश्चितः। अज्ञानिनः एव ते अविपश्चितः कीदृशाः नाम वेदवादरताः। नान्यदस्तीति वादिनः अविपश्चितः इमां पुष्पितां वाचं प्रवदन्ति। अस्य अयमर्थः उपरिष्टात् पश्यामश्चेत् एवं ज्ञायते, ये वेदवादरताः वेदे एव रताः भवन्ति वेदवादिनः, ते अन्यत् किमपि नास्ति इति वादिनः भवन्ति। तादृशाः अविपश्चितः ज्ञानाभाववन्तः पुष्पितां वाचं मनोरञ्जकं वाचं वदन्ति। एवं उपरिष्टादर्थः दृश्यते, परन्तु तत्र विशिष्टः एकः अर्थः अस्ति इति भाष्यकारः ब्रवीति। कथं नाम पुष्पिताम् इत्यस्य फलविषयिणीं वाचं। तत्र वेदवादरताः इत्यस्य अर्थः सुष्ठु भवति चेत् अन्यस्य सर्वस्यापि अर्थः अन्यः एव भवति। तद् कथमिति पश्यामः। वेदवादरताः नाम कर्मवाचकवेदवादरताः। वेदः द्विविधः, कर्मबोधकः ब्रह्मबोधकः इति। तत्र कर्मैव बोधयति वेदः इति ये वादं कुर्वन्ति तादृशाः अविपश्चिताः भवन्ति। तद्वत् पुष्पितां नाम फलविषयिणीं वाचं प्रवदन्ति इति तत्र अर्थः वर्तते। अर्थात् वेदैः यन्मुखतः उच्यते तत्रैव रताः इति। उदाहरणार्थं वयं छान्दोग्योपनिषदि द्रष्टुं शक्नुमः। इन्द्रः एवं विरोचनः उभावपि चतुर्मुखब्रह्माणं प्रति तपः कुरुतः उभावपि गत्वा ब्रह्मबोधनं करोतु इति ब्रह्माणं यदा अपृच्छतां तदा ब्रह्म वदति, ययेषोऽन्तरक्षिणि पुरुषो दृश्यते तद्ब्रह्म। नाम अक्षींषि पश्यतु तत्र अन्तः यत् पश्यति तदेव ब्रह्म। तदा इन्द्रः योग्यतानुगुणं तदन्तस्थं भगवन्तं दृष्टवान्। विरोचनस्तु दैत्यः सः चक्षुषि स्वस्य प्रतिबिम्बं दृष्ट्वा अहमेव ब्रह्म इत्यवगतवान् इति कथा श्रूयते। तादृशाः वेदैः यन्मुखतः उच्यते तत्रैव रताः ये भवन्ति ते अविपश्चितः फलविषयिणीमेव वाचं प्रवदन्ति। अतः तादृशः मा भवतु इति। इतोपि अन्ये केचन वदन्ति स्वर्गादिफलं विना नान्यदस्ति इति ये वदन्ति तेऽपि वादिनः। नाम नान्यदस्ति इति वादिनः इत्यस्ति खलु, तत्र स्वर्गादिफलं विना इति योजयन्ति। स्वर्गादिफलं विना नान्यदस्ति इति ये वदन्ति तेऽपि अविपश्चितः एवं फलविषयकमेव वादं वदन्ति। अतः बन्धुहननेन पापमागच्छति इत्येवं रूपेण भवान् मा वदतु इति उपदेशं दातुम् अयं श्लोकः प्रवर्तते। एवम् अन्यत्रापि त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निजयोगक्षेम आत्मवान् इति द्वितीयाध्याये एव अन्यः एकः श्लोकः। तत्र त्रैगुण्यविषयाः वेदाः नाम
सत्त्वरजस्तमोगुणविषयाः एव वेदाः भवन्ति। अतः निस्त्रैगुण्यो भवार्जुन, वेदरहितो भवार्जुन। नाम वेदमेव न पठेत्, वेदं त्यक्त्वा एव भवेत् इति आपाततः श्रूयते, परन्तु तस्य एवमर्थः नास्ति। त्रैगुण्यविषया वेदाः नाम त्रिगुणसम्बन्धि स्वर्गादि प्रतीततः अर्थ इव भाति। नाम उपरिष्टात् एवम् अर्थः भाति, परन्तु त्रैगुण्यविषयाः वेदाः इति यदा भासते तत्र निस्त्रैगुण्याः नाम प्रतिपादका एव वेदाः इति मा अवगच्छ इति अर्जुनं प्रति उपदिशति अयं श्लोकः इति। त्रैगुण्यविषयाः इति पदस्य व्याख्यानेन सम्यक् प्रतिपादयन्ति भाष्यकाराः। एवम् अन्यत्रापि सम्मोहात् स्मृतिविभ्रमः इति वर्तते। तत्र मोहः नाम इच्छा इति वयं सर्वेपि जानीमः। सम्मोहः नाम प्रकृष्ट इच्छा इत्येव अर्थः दृश्यते, परन्तु एवं नार्थः इति वदति भाष्यकारः। सम्मोहः नाम अकार्ये इच्छा, नाम यत् कर्तुं नार्हति तत्र इच्छा भवति चेत् तस्यैव सम्मोहः इति वक्तुं शक्यते इति नूतनमेव अर्थम् उक्त्वा गीतायाः अर्थस्य सार्थक्यं प्रतिपादितवान् भाष्यकारः। इतोपि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन, मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि इति द्वितीयाध्याये एव एकः श्लोकः। तत्र अयमर्थः भवतः कर्मणि एव अधिकारः अर्जुन, फलेषु कदाचिदपि न भवति। अर्जुनं परिस्मृत्य अस्मान् सर्वान् प्रत्यपि खलु वदति, अतः तत्र शङ्का आयात्येव। यतः वेदेषु स्वर्गकामो यजेत, ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्येवं श्रूयते। पुत्रेष्ट्या पुत्रकामो यजेत एवं फलश्रुतिः अवश्यम् अस्ति एव। अतः फलम् उद्दिश्य एव खलु वयं यागं कुर्मः। अतः फले स्वामित्वम् अस्माकमस्ति। यदा फलमुद्दिश्य वयं यागं कुर्मः तदा फलेपि स्वामित्वम् अस्ति खलु इति शङ्का मनसि आयाति। तां निराकरोति भाष्यकारः, तां शङ्कां निराकरोति भाष्यकारः। कथं नाम, यथा भैषज्यरोचनम्, औषधं स्वीकुर्मश्चेत् प्रथमं रोचकम् एकं वस्तु ददाति वृषक्, तद्वत् यागकरणे प्रवृत्तिम् उत्पादयितुं फलं श्रावयति वेदः। भागवतेपि एवम् उक्तिः वर्तते, रोचनार्थं फलश्रुतिः। तत्र इष्टजननाय यागे इष्टम् उत्पादयितुं फलश्रुतिः भवति, न तु तत्र फले स्वाम्यं तव अस्ति इति चिन्तयेत् इति। अत एव खलु अग्रे वदति निष्कामं ज्ञानपूर्वं च इति, निष्कामकर्म कुर्यात् इति तत्र वदत्येव श्रीकृष्णः। अनन्तरं एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुञ्चति, स्थित्वा स्याम् अन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति इति एकः श्लोकः अस्ति। तस्य अयमर्थः, ब्राह्मी स्थितिः नाम ब्रह्मणि एव स्थितिः इति। ब्रह्मणि स्थितिः नाम का इत्यस्य भाष्ये एवम् उक्तिः वर्तते, ब्रह्मविषया स्थितिः नाम ब्रह्मणः ज्ञानं प्राप्य ब्रह्माणमेव यदा उपासते तादृशी स्थितिः नाम असम्प्रज्ञातसमाधिः। तस्यां स्थित्वा एव जनः ब्रह्म अधिगच्छति, नाम जीवः ब्रह्म गच्छति, मुक्तिमेष्यति इत्यर्थः भवति। तत्र ब्राह्मी स्थितिः नाम ब्रह्मज्ञानं प्राप्य तत्रैव ब्रह्मज्ञानेन उपासनं कृत्वा ब्रह्म प्राप्नोति। परन्तु ज्ञानमेव खलु मोक्षकारणं, यदा ज्ञानं भवति तदानीमेव खलु मोक्षः भवेत्। परन्तु ब्राह्मी स्थितिः कुतः आगता मध्ये इति शङ्का आयाति। तत्र वदति, अन्येषां कर्मणां नाशः भवति, यथा वेदे एव वदति, तद् यथा इषिकातूलं वह्निना इति। नाम इषिका नाम पत्ति इति तेलुगुभाषायां वदन्ति। तत् यथा अग्निसंयोगेन झटिति नष्टः भवति, तद्वत् ब्रह्मज्ञानेः पापं ज्ञानेन नश्यति। पुष्करपलाशवन्निर्लिप्तः, ब्रह्मज्ञानप्राप्ति अनन्तरं यत् पुण्यपापादिकम् आगच्छति अस्माकं कर्मभिः, तस्य संश्लेषः अपि न भवति। अनन्तरं
गीतायामेव श्रूयते ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते अर्जुन। नाम ज्ञानानन्तरं पुण्यं पापं वा अस्मान् न स्पृशति, परन्तु प्रारब्धकर्म इति एकं भवति, तस्य तु भोगेनैव नाशः, अन्यथा नाशः एव न भवति। यतः अणुभाष्ये मध्वाचार्यैरेव उक्तमस्ति प्रारब्धकर्मणोऽन्यस्य ज्ञानादेव परीक्षयः इति। प्रारब्धकर्मणः अन्यस्य ज्ञानात् परीक्षयः, प्रारब्धकर्मणस्तु भोगेनैव परीक्षयः। अतः प्रारब्धकर्म भोगार्थं ब्रह्मज्ञानानन्तरमपि अत्रैव ब्राह्मी स्थितौ तिष्ठति, स्थित्वा अन्यत्र न विमुच्यति, मोहं प्राप्नोति, सुखं दुःखं वा न प्राप्नोति, एवं स्थित्वा अन्तकाले ब्रह्मनिर्वाणं गच्छति, परब्रह्म प्राप्नोति, मोक्षं प्राप्नोति इति अर्थः। अत्र प्रासङ्गिकवशात् अन्येषां मतानां दूषणमपि करोति भाष्यकारः। अक्षपादकणादानां साङ्ख्ययोगजटाभृतां मतमालं यये वेदं दूषयन्त्यल्पचेतसः। नाम एतादृशं यदुक्तं तत्सर्वमपि वेदमनुसृत्येव खलु उक्तं, तादृशवेदे एव प्रामाण्यं ये नाङ्गीकुर्वन्ति ते सर्वेपि त्यक्तव्याः एव इति सन्दर्भवशात् मध्वाचार्यः वदति। किञ्च अनन्तरं यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते इति एकः श्लोकः तृतीयाध्याये वर्तते। अस्य अर्थः एवम् अवगन्तुं शक्यते। अस्य अर्थं यस्तु आत्मरतिरेव स्यात्, आत्मनि एव रतिः नाम सेल्फिश्, आत्मतृप्तश्च आत्मनि एव तृप्तः, आत्मन्येव च सन्तुष्टः, तस्य अन्यत् किमपि कार्यं न विद्यते। तत् कथं? यस्य अत्र पदद्वयस्य ज्ञानेन अस्य श्लोकस्य अर्थः सुस्पष्टम् अवगच्छामि। अर्थं कथं नाम मानवः इति अत्र अस्ति। मानवः इत्यस्य केवलं मनुष्यः इति नास्ति, ज्ञानी भवति। ज्ञानी कथं नाम मनु अवबोधनी, बोधनार्थक धातुना अयं शब्दः निष्पन्नः इत्यतः मानवः नाम ज्ञानी इत्यर्थः। तर्हि आत्मरतिरेव स्यात्, यः ज्ञानी सः सेल्फिश् भवति वा, नाम स्वस्मिन्नेव रतिः भवति वा, तस्य आत्मतृप्तः भवति वा इति शङ्का याति। तत्र प्रमाणपुरस्सरम् इमां शङ्कां निरस्यति भगवान् आचार्यः। कथं नाम विष्णावेव रतिर्यस्य क्रिया तस्यैव नास्ति, आत्मन्येव रतिः नाम विष्णावेव रतिः इत्यर्थः। यतः बृहदारण्यकोपनिषदि वयं शृण्मः आत्मन्येवात्मानं पश्येत्। तत्र प्रथमः आत्मशब्दः जीववाचकः, द्वितीयः आत्मशब्दः ब्रह्मवाचकः, स एव मुख्यार्थः आत्मशब्दस्य गुणपरिपूर्णत्वम् इत्येवं तत्र वयं द्रष्टुं शक्नुमः। तद्वत् अत्रापि आत्मरतिः नाम विष्णौ रतिः यस्य भवति सः मानवः, सः ज्ञानी। आत्मतृप्तश्च नाम परब्रह्मणि एव तृप्तः, परब्रह्मणि एव सन्तुष्टः, नाम तेन ज्ञानेनैव सन्तुष्टः यः भवति तस्य कार्यं न विद्यते, नाम सः मोक्षं गच्छति इत्येवम् अत्र अर्थः। परन्तु भाष्ये अत्र एकः विशिष्टांशः प्रदर्शितः वर्तते। किमिति पश्यामः। सन्तोषः, तृप्तिः एवं सुखम् इति त्रीणि पदानि वयं पश्यामः। प्रायः त्रिषु पदेषु अपि समानः अर्थः इति वयम् अवगन्तुं शक्नुमः। परन्तु एवं नास्ति। सन्तोषस्तृप्तिकारणम् इति अभिधाने वर्तते। सन्तोषः नाम तृप्तेः कारणं। तर्हि सन्तोषः कः इत्यस्य भाष्ये व्याख्यानमस्ति। सुखजन्यः नाम सुखजन्यः भवति सन्तोषः, सन्तोषः भवति तृप्तेः कारणम्। अतः एवं त्रिषु अपि भेदः वर्तते। यतः आदौ सुखमायाति, तेन सन्तोषं प्राप्नुमः, नाम सन्तोषः नाम सुखजन्यः कश्चन विशेषः, सन्तोषं प्राप्नुमः। सन्तोषात् परं तृप्तिमाप्नुमः। तृप्तिः नाम अन्यत्र अलं बुद्धिः। सुखं परदर्शनादिनिमित्तमायाति,
प्रदीप सन्तोषः महोदय नमांसि। शुभाशयः। किञ्चित् स्वरम् उच्चैः क्रियते चेत् उत्तमं। कदाचित् अवश्यम् हा, अवश्यं महोदय। न श्रोतुं शक्नुमः भवतां आम् स्वरः। आं हा, महोदय। हा, तत्र सुखं नाम हा, इदानीं सम्यक्। परद परदर्शनादिनिमित्तं सुखं भवितुमर्हति। सन्तोषः नाम सुखेन यज्जायते तस्य सन्तोषः इति नाम। सन्तोषात् परं सन्तोषेण यज्जायते तद् भवति तृप्तिनाम्ना भवति। नाम तृप्तिः नाम अन्यत्र अलं बुद्धिः इति। एवम् अन्यत्र उक्तस्य अर्थस्यैव नाम शब्दतत्त्वम् इत्यादि ग्रन्थान् आधारीकृत्य अत्र निहितानां पदानाम् अर्थं सुष्ठु निरूपितवान् आचार्यः इति वक्तुं शक्यते। किञ्च अन्यत्र तृतीयाध्याये एव कर्मण एव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि इति एकः श्लोकः। अत्र कर्मणैव संसिद्धिम् आस्थिताः जनकादयः। एतावत्पर्यन्तं द्वितीयाध्याये श्रीकृष्णः किमुक्तवान्? सर्वमपि कर्म त्यक्त्वा ज्ञानेन मज्ज्ञानेनैव मोक्षमाप्नोति इति एवं सर्वमपि उक्तवान्। परन्तु अत्र कर्मणैव संसिद्धिम् आस्थिताः जनकादयः इति। तर्हि ज्ञानेन वा कर्मणा वा मोक्षः इति संशयः आयाति। यदि साक्षात् गीतां पश्यामः एतादृशी संशीतिः अवश्यं भविता एव। तदर्थं तत्र कर्मण इव इति पदस्य व्याख्यानेन एतत् संशयं निवारयति भगवान् आचार्यः। कथं नाम कर्मण इव इत्यस्य कर्मणा ज्ञानं प्राप्यैव इति अर्थं वदति। यतः जनकादीनामपि ज्ञानित्वं भारतादिषु प्रसिद्धमेव वर्तते। अतः जनकादयः मोक्षं प्राप्तवन्तः नाम कर्मणा ज्ञानं प्राप्य ततः एव मोक्षं प्राप्तवन्तः इति अर्थः अवगन्तव्यः। परन्तु तदुपरि शङ्का जायते। ब्रह्मज्ञानेन वा मुक्तिः प्रयागमरणेन वा अथवा स्नानमात्रेण गोमत्यां कृष्णसन्निधौ इति। ब्रह्मज्ञानेन वा मुक्तिः, अत्र वा इति विकल्पः दृश्यते। ब्रह्मज्ञानेन मुक्तिः भवति, एवं प्रयागमरणेनापि मुक्तिः भवति, गोमत्यां स्नानमात्रेणापि मुक्तिः भवति इति उक्तमस्ति। अत्र विकल्पेन कर्मणा वा ज्ञानेन वा मोक्षः भवितुमर्हति इति स्मृतिग्रन्थेषु उक्तं खलु। तर्हि कर्मणैव इति अथवा ज्ञानेनैव इति कथं वक्तुं शक्यते इति अन्यः आक्षेपः। तदुपरि नारदपुराणवचनेन इमां शङ्कां निरस्यति भगवान् आचार्यः। कथं नाम यानि तीर्थादिवाक्यानि कर्मादिविषयाणि च स्थावकान्येव तानि, नाम स्तोत्रं कर्तुमेव एवं वदन्ति, न तु साक्षात् तेषां तादृश प्राबल्यं वर्तते इति। यथा लोके वयं पश्यामः भृत्यं प्रति इदानीं गवर्नमेंट आफीस् इत्यादिकं गच्छामश्चेत् यत्किञ्चित् कार्यं भवेत् तत्र अयमेव राजा अस्ति किं राज्ञा इति वयं वदामः भृत्यं प्रति। तत्र यद्यपि सः राजा नास्ति परन्तु राज्ञा वयं यत् कार्यं सम्पादयितुम् इच्छामः तत् कार्यं परम्परया एषः सम्पादयति इत्यर्थे एवं स्तोत्रं कुर्मः खलु। तद्वदेव अत्रापि एतादृशवचनानि स्थावकानि सन्ति अथवा अज्ञानां मोहकानि वा। ये च विरोचनादिवत् अज्ञानिनः भवन्ति तेषां मोहनाय एतादृशं वाक्यं प्रवृत्तमस्ति स्मृतिग्रन्थेषु इति गरुडपुराणे नारदपुराणे एवम् उक्तमस्ति। भवेन्मोक्षस्तु मद्दृष्टेः नान्यथस्तु कथञ्चन, नाम मदपरोक्षज्ञानेनैव भगवदपरोक्षज्ञानेनैव मोक्षः भवति, न अन्यतः प्रयागादि मरणादिना कथञ्चन न अन्यतः मुक्तिं भवति इत्येवं। तत्रैव अन्यदपि प्रमाणं वदति। ब्रह्मज्ञानं विना मुक्तिः न कथञ्चिदपि इष्यते, प्रयागादेश्च या मुक्तिः ज्ञानोपायत्वमेव हि। तर्हि प्रयागमरणादीनां मोक्षकारणत्वं कीदृशं नाम मोक्षोपायत्वमेव ज्ञानोपायत्वमेव इत्यर्थः। प्रयागादिमरणेन ज्ञानं प्राप्नोति, एवं गङ्गास्नानेन ज्ञानं प्राप्नोति, तेन ज्ञानेन अपरोक्षज्ञानं प्राप्य ततः मुक्तो भविष्यति इति अर्थः तत्र अवगन्तव्यः इति भाष्यकारः वदति। एवम् अन्यत्र
विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि शुनि चैव श्वपाके च पंडिताः समदर्शिनः इति एकः श्लोकः। नाम समदर्शी यः भवति सः पंडितः भवति। समदर्शी नाम विद्या विनय संपन्नः ब्राह्मणः, गौः, हस्ती, शुनकः, श्वपाकः एतेषां सर्वेषामपि समानतां यः पश्यति सः समदर्शी। परन्तु एतेषां सर्वेषां साम्यं द्रष्टुं वयं शक्नुमः वा? यदि साम्यं पश्यामः कथं पश्यामः? नाम तत्र एवं साम्यं द्रष्टुं नार्हामः, यतः तत्र पूजादिकं विभिन्नरीत्या एव वयं कुर्मः। तर्हि कथमत्र अर्थः अवधेयः इत्यस्य भाष्यकारः वदति परमेश्वरस्वरूपाणां तत्स्थानां नाम एतेषाम् अन्तर्निहितानां परमेश्वरस्वरूपाणां साम्यं यः पश्यति सः समदर्शी भवति इति एकं विशिष्टमेव अर्थं वदन्ति भाष्यकाराः। एवम् अन्यत्रापि गृहन्मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। अत्रापि समबुद्धिः इत्यस्ति। कुत्र? नाम साधुषु अपि च पापेषु। अन्यत्रापि सुहृत्सु मित्रेषु अरिषु उदासीनेषु मध्यस्थेषु द्वेष्येषु बन्धुषु च यः समबुद्धिः भवति सः विशिष्यते इति। अत्र कथम् एतेषां सर्वेषामपि समबुद्धिः नाम सर्वेषां मध्ये समबुद्धिः कथं भवति? नाम सर्वेपि चिद्रूपाः जीवाः एव भवन्ति। तत्र साधुत्वादिकं सर्वमपि स्वायत्तं नास्ति, स्वतः न किञ्चिदस्ति, परन्तु ईश्वरकृतमेव अस्ति इति यः पश्यति सः भवति तत्र समबुद्धिः। एतद् केवलं स्ववचोभिः नोक्तं, परन्तु ब्रह्मपुराणवचनेन उक्तं। यतः किन्तु तत्र साधुपापादीनां पूजादिषु साम्यं नास्त्येव। अत्र अयम् अंशः मुख्यतः द्रष्टव्यः अस्ति। अत्र सुहृत्, मित्रम्, अरिः, उदासीनः इत्यादि बहूनि पदानि सन्ति। सुहृत् नाम मित्रमेव खलु, तयोर्मध्ये कः भेदः इति वयम् अवगन्तुं न शक्नुमः। तत्र स्मृतिग्रन्थम् उदाहृत्य बहु सुष्ठु प्रतिपादितः तेषां शब्दानाम् अर्थः। यथा प्रत्युपकारनिरपेक्षया उपकारं यः करोति सः सुहृद् भवितुमर्हति। क्लेशस्थानं निरूप्य यः रक्षां करोति सः मित्रं भवति। अतः मित्रमन्यत् सुहृदन्यः इति अवगन्तुं शक्नुमः। पुनरेकवारं पश्यामः। निरपेक्षया प्रत्युपकारं विहाय उपकारं यः करोति सः सुहृत् भवति। क्लेशस्थानं नाम क्लेशः यतः जायते तत् स्थानं निरूप्य तद् अवगमयित्वा यः रक्षां करोति सः भवति मित्रम्। एवम् अरिः नाम वधादिकर्ता भवति। उपकारे अपकारे च यः उदास्ते सः उदासीनः भवति। कर्तव्यम् उभयमपि साधु असाधु वा उभयमपि यः करोति सः मध्यमः भवितुमर्हति। द्वेष्यः नाम द्वेषं कर्तुं योग्यः कः, कीदृशः नाम यत्किञ्चित् अपकारं यः करोति सः द्वेषः भवति इति वयं जानीमः। परन्तु अत्र विशेषांशः उक्तः आवासितकृते नाम अस्माकं वासादिकं सर्वमपि यः निष्कासयति तादृशः भवति द्वेषः। एते सर्वेपि अर्थाः मदुक्ताः न सन्ति, परन्तु गरुडपुराणे सन्ति इति गरुडपुराणवचनम् उल्लिखति। अत्र द्वेष्यो वासितकृत् कार्यमात्रकरीतु मध्यमः प्रियकृत् प्रियो निरूप्यापि क्लेशं यः परिरक्षति पमित्रमुपकारञ्च अनपेक्षोपकारकृत् यस्ततः सः सुहृत् प्रोक्तः शत्रुश्चापि वधादिकृत् इति। एवम् अनन्तरं पञ्चदशाध्याये द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते इति श्लोकः। तत्र क्षरः अक्षरः इति द्वौ पुरुषौ विद्येते इति उक्तम्। क्षरः नाम सर्वाणि भूतानि। सर्वाणि भूतानि इति यः अर्थः अस्ति तत्र भाष्ये वदति क्षरः नाम ब्रह्मादीनि
इति उक्तं। नाम ब्रह्मपर्यन्तमपि यानि भूतानि सन्ति, ये च पदार्थाः सन्ति, तेषां सर्वेषामपि क्षर इति नाम। अक्षरः नाम कूटस्थः, कूटं नाम आकाशः, तत्र यत् तिष्ठति प्रधानं लक्ष्मीः, सा एव कूटस्थः, तस्यैव अक्षरः इति नाम। तत्रापि प्रमाणं वदन्ति, श्रुतिमेव प्रमाणत्वेन वदन्ति। प्रजापतिप्रमुखाः सर्वजीवाः अक्षराः, अक्षरः पुरुषो वै प्रधानम्। नाम अत्र यत्किमपि वदतु नाम भाष्यकारः, तत्र सर्वत्रापि एकं प्रमाणम् उदाहृत्यैव वदन्ति इति तेषां भाष्यकाराणां औन्नत्यं वक्तुं शक्नुमः। अन्यत्र अत्र तु बहवः आधुनिकाः अपि एवं वदन्ति, किमिति नाम सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। अत्र प्रायः मत्कृते 6 वर्षेभ्यः पूर्वम् एकः इदानीं शास्त्रवेत्ता इति पदम् अलङ्कृतवान् एकः उक्तवान्। किमिति नाम गीताग्रन्थे बहवः त्यक्तव्यांशाः सन्ति, तान् सर्वानपि त्यजामश्चेत् गीता अद्भुतग्रन्थः भवितुमर्हति। परन्तु गीतायाम् एकैकम् अक्षरमपि बह्वर्थगर्भितमस्ति इति यः न जानाति स एव एवं वक्तुं शक्नोति इति अत्र प्रस्तोतुमिच्छामि। एवं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इति श्लोकः। कृष्णः 17 अध्यायेषु हे अर्जुन स्वोचितं कार्यं करोतु, युद्धं करोतु, स्वधर्मं परिपालयतु इत्येवं सर्वमपि उक्त्वा अन्ते आगत्य सर्वधर्मान् परित्यज्य, सर्वान् धर्मान् त्यजतु, मामेकं शरणं व्रज, नाम मम एव उपासनं करोतु, अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि। तर्हि युद्धः केन करणीयः, युद्धः करणीयो वा न वा, कर्म करणीयं वा न वा इति परस्परव्याहतिः तत्र आयाति खलु इति सामान्यतया शङ्का जायते एव। तस्य परिहारं करोति भाष्यकारः, यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते। यः कर्मफलं त्यजति सः एव त्यागी इति अभिधीयते लोके। एवञ्च अत्र धर्मत्यागः नाम, धर्मः नाम कर्म इति, तादृशकर्मणा जन्यं फलं परित्यज्य मामेकं शरणं व्रज, नाम निष्कामं कर्म कुरु इत्येव अत्रापि कृष्णः वदति। तदेव खलु वदति कर्मसन्न्यासयोगः, कर्म त्यजतु, कर्म नाम सकामं कर्म त्यजतु, निष्कामं कर्म अवश्यं करोतु इति अर्जुनं प्रति उपदिशति भाष्यकारः इत्येवं वयम् अवगन्तुं शक्नुमः। तथैव एतेषां प्रत्येकस्मिन्नपि वाक्ये, गीतायाः प्रत्येकस्मिन्नपि वाक्ये एतेषां विवरणम् अतिविनूत्नमेव आभाति। एतादृशमेव नास्ति, अन्यत्रापि पश्यामः। विभूतियोगे ये विचाराः सन्ति ते उपरिष्टात् द्रष्टुं बहु सरलाः सन्ति, परन्तु तत्र विचारेण बहवः आशङ्काः जायन्ते, बह्व्यः आशङ्काः जायन्ते। यतः उदाहरणार्थं पश्यामः, आयुधेषु सुदर्शनादपि उत्तमः भवति वज्रायुधः तत्त्वं, पाण्डवेषु भीमसेनादपि अर्जुनः उत्तमः, यज्ञेषु ज्ञानयज्ञादपि जपयज्ञः उत्तमः, वेदेषु ऋग्वेदादपि सामवेदः उत्तमः इत्युक्तमस्ति। नक्षत्रमेव नास्ति चन्द्रः, तादृशः चन्द्रः नक्षत्रेषु श्रेष्ठः इत्युक्तमस्ति। जलचर एव नास्ति वरुणः, तादृशः वरुणः जलचरेषु श्रेष्ठः इत्युक्तमस्ति। परन्तु एतत् सर्वं कथमस्ति? अज्ञानवशात् एवम् उक्तवान् वा श्रीकृष्णः, अथवा अन्यथा एव प्रक्षेपादिना एवं जातं वा इत्येवं बह्व्यः आशङ्काः जायन्ते, बहवः विचाराः मनसि उद्भवन्ति। तेषां सर्वेषामपि निवारणं केवलं मध्वाचार्यस्य भाष्येणैव भवति इति वक्तुं शक्यते। यतः तेषां विवरणमेवमस्ति, विभूतयः चतुर्धा विभक्ताः सन्ति। यथा मुनीनामप्यहं व्यासः, मुनिषु व्यासः अस्मि, वृष्णीनां वासुदेवोऽस्मि,
सिद्धानां कपिलो मुनिः रामः शस्त्रभृतामहम् इति साक्षात् विभूतयः यत्र सन्ति तान् निरूपितवान् श्रीकृष्णः। एवम् इन्द्रियेषु मनः रुद्रेषु शङ्करः, एकादशरुद्राः सन्ति, तेषु शङ्करः अपि एकः अस्ति इति जानीमः एव वयं। तत्र शङ्करः। एवं गजेषु ऐरावतः, अश्वेषु उच्चैश्रवः इति तेषु सजातीयश्रेष्ठप्रदविभूतयः सन्ति इति। एवं पाण्डवेषु भीमादनन्तरम् अर्जुनः, आयुधेषु वज्रायुधं सुदर्शनायुधात् अनन्तरं, यज्ञेषु जपयज्ञः, एतत् सर्वमपि सजातीय एकदेशश्रेष्ठविभूतयः इत्येवं तत्र श्रेष्ठप्रदविभूतयः इति तत्र उक्तमस्ति। एवं नक्षत्रेषु चन्द्रः, जलचरेषु वरुणः इत्यादयः तु विजातीयश्रेष्ठप्रदविभूतयः। तत्र सजातीयत्वं यदा भवति तर्हि तेषु श्रेष्ठमिति वक्तव्यं, तत्र विजातीयश्रेष्ठप्रदवस्तुषु इति उक्त्वा भाष्ये विवरणं दत्त्वा तत्र बहु सुष्ठु विभूतियोगे ये च संशयाः उत्पद्यन्ते तान् सर्वानपि निवारितवान् आचार्यः इति वक्तुं शक्यते। एवमेव द्वादशाध्याये कृष्णस्य उपासनं करणीयं वा अथवा अव्यक्तस्य उपासनं करणीयं वा इति अर्जुनः प्रश्नं पृच्छति। तत्र केचन एवं भाष्ये निरूपयन्ति, सगुणोपासनं श्रेष्ठं वा निर्गुणोपासनं श्रेष्ठं वा इति। परन्तु श्रीमदाचार्यः स्वीयभाष्ये एवं वदति, नारायणोपासनं श्रेष्ठं वा महालक्ष्म्याः उपासनं श्रेष्ठं वा। द्वयोः उपासनयापि मोक्षः लभ्यते खलु इति अर्जुनस्य आशयः। तत्र प्रमाणपुरस्सरम् अमुं विषयं विचार्य नारायणस्यैव उपासनं श्रेष्ठम् इति बृहदारण्यकादि मन्त्रप्रदर्शनपूर्वकं श्रीकृष्णस्यैव उपासनं करणीयम् इति तत्र निरूपितमस्ति इति भाष्यकाराः निरूपितवन्तः। अयमेव सन्देशः गीतायाः इत्यपि निरूपितवन्तः। एवम् एतादृशं पदानां श्लोकानाम् अर्थं त्यक्त्वा अव्ययानामपि अर्थं सम्यक् निरूपितवन्तः भाष्यकाराः। मात्रा स्पर्शास्तु कौन्तेय इत्यत्र ऋतुशब्दः काकुस्वरेण उक्तः, गतासु न गतासूंश्च इत्यादिस्थलेषु च शब्दः इवार्थे प्रयुक्तः इत्येवं रूपेण गीताभाष्ये बहु सम्यक् निरूपितवान् भाष्यकारः। अस्यैव भाष्यकारस्य अन्यः ग्रन्थः भाष्यरूपः एव भवति। यथा मध्वाचार्यः आदौ ब्रह्मसूत्रभाष्यं विलिख्य तदर्थविशदीकरणाय अनुभाष्यम् अर्थात् अनुव्याख्यानं लिखितवान्। तत्र तत्समर्थनाय एवं स्वयं वदति, स्वयं कृतापि तद्व्याख्या क्रियते स्पष्टतार्थतः इति अनुव्याख्याने यथा उक्तं तद्वदत्रापि गीतातात्पर्यनिर्णयः इति गीताभाष्ये ये च विषयाः उक्ताः तेषां नाम संक्षेपतः सूचितानाम् अर्थानां विशदीकरणात् अथवा निक्षिप्य तत्र उक्तानां विषयाणाम् एकत्र संग्रहणाय वा अथवा भाष्ये गीताभाष्यग्रन्थे अनुक्तानामेव विषयाणां स्पष्टीकरणार्थं तेषां विषयाणाम् अत्यन्तं स्पष्टतया वक्तुं स्वोक्तार्थस्य दृढीकरणार्थं च अपरः ग्रन्थः गीतातात्पर्यनाम्ना श्रीमदाचार्येण लिखितम् इति ग्रन्थः लिखितः इति वयम् अवगन्तुं शक्नुमः। अथापि तत्र कांश्चन अंशान् इदानीं पश्यामः। महोदय समयः अस्ति खलु? महोदय समयः इतोपि अस्ति खलु? आम्, इतोपि 10 निमेषेषु समापयामः। तत्र गीतातात्पर्ये च आरम्भे गीताम् अवतारयितुम् आचार्यः एवं वदति, स्वविहितवृत्त्या भक्त्या भगवदाराधनमेव परमः धर्मः, तद्विरुद्धः सर्वोऽपि अधर्मः, यतः सर्वस्यापि भगवदधीनत्वात् इति बोधयति भगवान् नारायणः इति गीतायाः प्रतिपाद्यं वस्तु सर्वशास्त्रार्थसारं सर्वमपि अत्र संगृहीतवान् भगवान् आचार्यः। एवं गीता प्रतिपाद्यत्वेन
अत्र अनेके विषयाः सङ्गृहीताः सन्ति। यथा स्वधर्मेणैव भगवदाराधनस्यैव कर्तव्यत्वं, तदन्यस्य याज्यत्वं, विष्णुभक्तेः सर्वोत्तमत्वसाधनत्वं, ज्ञानिनः अपि मोक्षस्य भगवदधीनत्वं, सर्वस्मात् भगवतः भेदः, सर्वस्य तदधीनत्वं, भगवतः सर्वगुणपरिपूर्णत्वं, सर्वशास्त्राणां भगवत्परम् इत्यादयः विषयाः प्रमेयाः गीतायां निरूप्यन्ते इत्येवं विपुलतया तत्तत्प्रमेयप्रतिपादकगीताश्लोक उदाहरणेनैव अत्यन्तं समीचीनतया प्रदर्शितवन्तः श्रीमदाचार्याः। एवम् आदौ एव गीताभाष्ये यदुक्तं तत् स्पष्टीकरणार्थमेव गीतातात्पर्यं लिखितम् इति अयम् आचार्यः समसूचयति। एवं तत्र अयं विशेषः अस्ति गीतातात्पर्ये, ये च गीतायाम् उक्ताः विषयाः प्रमेयाः सन्ति अतिमुख्याः, तेषां सर्वेषामपि प्रतिपादनं गीता उक्तीनां सङ्कलनेनैव अत्र कृतवन्तः भाष्यकाराः इति तद् अग्रे पश्यामः। किञ्च गीतायाः बह्वर्थगर्भितत्वं प्रदर्शयति तात्पर्यं। यतः आदौ एव उक्तं गीतायाः दशार्थाः सन्ति इति, तत्र एवं बहून् अर्थान् वक्तुमेव इदं तात्पर्यमपि प्रवर्तते इति वक्तुं शक्नुमः। अत्र उदाहरणार्थं पश्यामः। नासतो विद्यते भावः, नाभावो विद्यते सतः इति श्लोकव्याख्यानमेव अत्र एकं निदर्शनं भवितुमर्हति। गीताभाष्ये तु असत्शब्दस्य प्रकृतिपरत्वं, सत्शब्दस्य ब्रह्मपरत्वम् उक्त्वा असतः अभावः इति पदच्छेदं च स्वीकृत्य न केवलम् आत्मा नित्यः किन्तु प्रकृतिः ब्रह्म च नित्यम्, आत्मनः नित्यत्वसाधने दृष्टान्तप्रदर्शनपरतया अयं श्लोकः व्याख्यातः वर्तते। परन्तु गीतातात्पर्ये सदसत्शब्दयोः सत्कर्म असत्कर्मपरत्वं, नाम नासतो विद्यते भावः इत्यत्र असतः नाम असत्कर्मणः इत्यर्थः। भावाभावशब्दयोः सुखदुःखपरत्वं सप्रमाणं प्रदर्श्य, भावः नाम सुखम्, अभावः नाम दुःखम् एवं प्रदर्श्य भगवद्वेषी हननरूपस्वधर्मस्य तत्कर्मत्वात् भवान् सत्कर्म नाम युद्धं करोतु। यतः सत्कर्मणः सकाशात् दुःखस्य उत्पत्तिः न भवति, असत्कर्मणः सकाशात् सुखमपि नोत्पद्यते। अतः बन्धुहननादिरूपात् युद्धात् सत्कर्मणः परलोके दुःखशङ्का एव मा भूत्, तादृशदुःखशङ्कया युद्धत्यागः अवश्यं न करणीयः इत्येवं मनोज्ञरूपेण व्याख्या कृता अस्ति गीतातात्पर्ये। एवम् अत्यन्तं स्वरसान् अपूर्वान् विषयान् वदति अयं मध्वाचार्यः इति तस्य व्याख्यानस्य वैशिष्ट्यं वक्तुं शक्नुमः। यतः त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन इति श्लोकं व्याख्याति आचार्यः। कथं नाम त्रैगुण्याख्यं विषयं नाम त्रैगुण्याख्यं विषयं सत्त्वरजस्तमोगुणाख्यं विषयम् अथवा फलानुसम्बन्धाख्यं विषयं यापयन्ति नाम अपगमयन्ति इति त्रैगुण्यविषयाः वेदाः। नाम फलस्वाम्यं यापयन्ति, केवलं स्वर्गादिकमेव फलम् इति या बुद्धिरस्ति तस्य निस्सरणं करोति वेदः इति तान् आश्रित्य निस्त्रैगुण्यो भव, सत्त्वरजस्तमोगुणाभाववान् भव अथवा फलसम्बन्धी मा भव इत्येवम् आचार्यः वदति। अत्र केचन वदन्ति इयं च क्लिष्टकल्पना वर्तते, तत्सर्वमपि तेषां व्याख्यानकौशलं विना अन्यत् किमपि नास्ति। अतः तेषां ग्रन्थेषु सर्वेष्वपि बहवः इदानीमपि एवं कथयन्ति, व्याख्यानकौशलेन तेषां मतसमर्थनाय ते यत्किमपि वदन्ति तत्सर्वं प्रमाणरूपेण स्वीकुर्वन्ति इति बहवः वदन्ति। ते उक्तवन्तः इत्यतः एव प्रमाणमिति न स्वीकुर्मः, किन्तु ते यद्यद् वदन्ति तत्र सर्वत्रापि प्रमाणं यच्छन्त्येव। अत्र तु प्रमाणं वदति आश्रित्य वेदांस्तु पुमान् त्रैगुण्यविषहारिणः। अत्र पश्यन्तु, त्रैगुण्यविषहारिणः
निस्त्रैगुण्यो भवेन्नित्यं वासुदेवैकसंश्रयः। अस्य अर्थं तु जानीमः एव। इति एतादृशं वाक्यं स्वव्याख्याने प्रमाणयतः आचार्यस्य इयं कल्पना क्लिष्टा इति के वदन्ति? प्रमाणपरिचयः एव येषां न भवति ते एव एवं वदन्ति इति वक्तुं शक्यते। अपि च इमं श्लोकमेव गीताभाष्ये वेदानां परोक्षार्थत्वात् त्रिगुणसम्बन्धि स्वर्गादिप्रतीतितः अर्थ इव भाति। नाम वेदानाम् अयमर्थः प्रतीतितः नाम आपाततः स्वर्गादिरेव अर्थः इत्येवं भवति। परन्तु वेदाः परोक्षवादिनः नाम परोक्षमेव विषयं प्रतिपादयन्ति। अतः प्रातीतिकार्थे भ्रान्तिं मा कुरु इति व्याख्यातुः आचार्यस्य अक्लिष्टे व्याख्यानेपि शक्तिः कुण्ठिता नैव भवति। अतः गीतायाः अनेकार्थान् प्रदर्शयितुमेव अयमाचार्यः अन्यमेकं ग्रन्थमपि रचितवान् इति अनेन ज्ञायते। एवमेव अस्मिन्नेव श्लोके नासतो विद्यते भावः नाभावो विद्यते सतः इत्यस्मिन्नेव श्लोके सत्कार्यवादः दृश्यते। नाम सतः एव उत्पद्यते, असतः उत्पत्तिर्नैव भवति। एवं सांख्यानां मतमस्ति एवं मृद्घटयोः अभेदः अस्ति। तत्र मृदि घटः विद्यते एव, अतः विद्यमानः एव घटः मृदा उत्पन्नः इत्येवं ते वदन्ति। परन्तु तस्य वादस्य निराकरणं वयं कुर्मः। कथं? तत्र भेदज्ञापनम् अस्ति। नाम मृत् कम्बुग्रीवादिमान् न इति ज्ञानमस्ति। एवमेव व्यवहारः अपि अस्ति। अतः व्यवहारम् अनुभवं दृष्ट्वा एव सिद्धान्तः करणीयः। अतः सता एव सत् उत्पद्यते इति वक्तुं न शक्यते। तर्हि असतापि सद् उत्पद्यते वा? यत् असत् पूर्वं मृदाकारे घटः असन्नासीत्, तस्य उत्पत्तिः अनन्तरम् अभवत् इति वयं वक्तुं शक्नुमः। अतः असतः घटस्यापि सद्रूपेण उत्पत्तिः भवितुमर्हति। तर्हि असतः शशविषाणादेरपि उत्पत्तिः भवतु इति चेत् असतः नाम त्रैकालिक असतः उत्पत्तिः न भवति, परन्तु तात्कालिक असतः प्रागभावस्य प्रतियोगी यः भवति तस्यैव उत्पत्तिः भवितुमर्हति। अतः सतः एव उत्पत्तिः इति सांख्यानां मतं समीचीनं नास्ति इति तत्र वयं वदामः। एवम् अन्यत्रापि नासतो विद्यते भावः नाभावो विद्यते सतः इत्यस्य सच्चेन्न बाध्येत असच्चेन्न प्रतीयेत इति एतत् वाक्यं स्वीकृत्य सदसद्विलक्षणत्वम् अनिर्वचनीयत्वं विश्वस्य ये प्रतिपादयन्ति तेषामपि व्याख्यानं समीचीनं नास्ति इति श्रुतिप्रमाणैः नाम भेदश्रुतीः उदाहृत्य तादृशं विश्वस्य सदसद्वैलक्षण्यं नास्ति, किन्तु सत्त्वमेव अस्ति। विश्वं सत्यं तन्नमोघम् इत्यादिरूपेण श्रुतीः उदाहृत्य तमपि मतं खण्डयति आचार्यः इति अयमपि विशेषः अस्ति। किञ्च अनन्तरं परमतखण्डनं तु अत्र असम्बद्ध एव खलु। परमतस्य खण्डनं किमर्थं करोति आचार्यः? असम्बद्धमानीय एवं करोति इति केचन शङ्कितुं शक्नुवन्ति। परन्तु तत्र पश्यन्तु, द्वितीयाध्याये जीवेश्वरयोः ऐक्यनिरासः कृतः। यतः अर्जुनं प्रति उपदिश्यमानेषु प्रमेयेषु अन्यतमं भवति स्वधर्मस्य भगवदाराधनतया आचरणीयम्। जीवेश्वरयोः उभयोरपि नित्यत्वेन ईश्वरस्य अतिशयाभावात् किं तदाराधनेन इति शङ्कायाम् ईश्वरस्य अतिशयः प्रदर्शितः। अविनाशि तु तद्बुद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। तत्र अविनाशी ईश्वरस्य अभिप्रेतः अतिशयः सर्वथा अविनाशित्वम्। तत्र विनाशस्तु चतुर्धा उक्तः वर्तते भाष्ये। एवं गीतातात्पर्ये कथं नाम अनित्यत्वं देहहानिः दुःखप्राप्तिरपूर्णता नाशश्चतुर्विधः प्रोक्तः तदभावो हरेः सदा तदन्येषां तु सर्वेषां नाशाः केचिद्भवन्ति इति वराहपुराणस्य वचनम् आधारीकृत्य गीतातात्पर्ये भाष्यकारः वदति।
तत्र जीवस्वरूपस्य नित्यत्वेपि तद्देहस्य नित्यता नास्ति। एवञ्च जीवस्य देहहानिरूपम् अनित्यत्वम् अस्ति एव, ईश्वरस्य तु तदपि नास्ति इति ईश्वरस्य विशेषः। तर्हि देहः नाम अनित्यः एव भवति, ईश्वरस्य यदि देहः भवति तर्हि तस्यापि अनित्यत्वमेव स्यात् खलु इति तत्र पुनः आशङ्का जायते। तां शङ्कां गीताचार्यः गीतावचनेनैव निराकरणं करोति। अन्तवन्त इमे देहाः इति वचनं। तत्र इमे इति वचनमस्ति। इमे नाम प्रत्यक्षतः यद् दृश्यते तत्रैव इमे, अयम्, इमौ, इमे इति। एवम् इमे नाम अत्र यद् अस्ति तदेव खलु वयं वदामः। तर्हि अन्तवन्त इमे देहाः नाम पञ्चभूतयुक्ताः प्राकृतिकाः देहाः एव नाशयोग्याः भवन्ति, परन्तु ईश्वरस्य देहः अप्राकृतः, अतः तस्य नाशः एव न भवति। अतः ईश्वरस्य औन्नत्यं वर्तते एव। परन्तु तत्रैव वदति मोक्षं ये प्राप्तवन्तः जीवाः तेषामपि देहः ईश्वरवत् इति एकत्र उक्तमस्ति। तर्हि पुनः आक्षेपः आयाति, जीवेश्वरयोः ऐक्यं मुक्तौ भवतु, अत्र नास्ति चेदपि प्रपञ्चे नास्ति चेदपि मुक्तौ तयोरैक्यं भवतु इति आक्षेपः आयाति। परन्तु तत्रापि मुक्तौ ईश्वरस्य अतिशयः अस्त्येव। किमर्थं नाम तयोः जीवेश्वरयोः ऐक्यं तत्रापि न भवति इति यदैक्यं तत्र सन्दर्भतया प्रतिपादितं वर्तते तस्यैव निरासः द्वितीयाध्याये कृतः इति। कथं नाम ब्रह्मवेद ब्रह्मैव भवति इति, ब्रह्मैव भवति नाम ब्रह्म इव भवति इत्येव अर्थः करणीयः। तत्त्वमसि नाम स आत्मा अतत्त्वमसि इति वक्तुं शक्यते। अहं ब्रह्मास्मि नाम अहं ब्रह्मसदृशः, एवम् इत्यादिरूपेण श्रुतीनां भेदविरोधेन व्याख्या अन्यैः या कृता तां निरस्य भेद अविरोधेनैव एतेषां श्रुतिवाक्यानाम् अर्थं कृत्वा तस्य साधुता समर्थिता अस्ति, ऐक्यस्य निरासोऽपि कृतः अस्ति इति अत्र अयं विशेषः। एवम् अन्यत्रापि गीतायां कर्मसन्न्यासः उक्तः। तत्र कर्मसन्न्यासः नाम ये भ्रमजनकाः विषयाः सन्ति तादृशाः विदुषामपि भ्रामिकाः उक्तयः विपुलाः सन्ति गीतायां। तत्र कर्मसन्न्यासयोगे कर्म त्यजतु इति वर्तते। कर्म यः कोऽपि त्यक्तुं शक्नोति वा? किमर्थं नाम न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्, यः कोऽपि कर्म अकृत्वा एकं क्षणमपि स्थातुं न शक्नोति इति स्मृतिवचनमस्ति। अतः कथं कर्मत्यागः भवितुमर्हति? किञ्च अग्रे एव गीतायाम् उक्तमस्ति, ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः इति। नाम सङ्गं त्यक्त्वा फलं त्यक्त्वा कर्माणि करोति इत्यस्ति। अतः व्याहतिरेव सम्भवति खलु इति तयोः द्वयोः वाक्ययोः सामञ्जस्ये अयमर्थः भवति। सङ्गं त्यक्त्वा नाम कर्मसन्न्यासं करोतु इत्यस्य कर्मफलस्य न्यासं करोतु, कर्मफलं त्यक्त्वा केवलं कर्माणि करोतु। यः एतादृशं कर्म करोति सः ब्रह्म प्राप्नोति इत्येवम् अर्थं बहु सुष्ठु गीतावाक्यमेव उदाहृत्य अयं भाष्यकारः समर्थयति। तदेवं जीवकर्तृत्वविचारः। एवं कुत्रापि गीतायां पुनरुक्तिः नास्ति इति। यतः बहुत्र वयं पश्यामः एवं कर्म करोतु, कर्म मा करोतु, कर्म करोतु, कर्म मा करोतु इति। तत्र सर्वत्रापि एकैकं विशेषमुक्त्वा गीतायां कुत्रापि पुनरुक्तिः नास्ति इत्येवम् अस्मिन् एव भाष्ये प्रतिपादितम् इत्यपि अस्य भाष्यस्य वैशिष्ट्यं वक्तुं शक्नुमः। एवं साक्षी प्रमाणं भवितुमर्हति। अन्यः अन्तिमः एकः विषयः अस्ति, कः नाम विशेषः इति कश्चन पदार्थः श्रीमद् आचार्योपज्ञः एव द्वैतसिद्धान्ते सामान्यपरिचयवतामपि एवं ज्ञातः विषयः एव। तत्र अनुव्याख्यानादिग्रन्थेषु एवं तर्कताण्डवादिग्रन्थेषु बहुत्र अस्य विषये चर्चा विहिता अस्ति, महान् चर्चा अस्ति।
तत्र। परन्तु अत्र विश्वरूपाध्याये अस्य साक्षात् प्रतिपादनं दृश्यते इति गीतातात्पर्ये श्रीमदाचार्यः वदति। कथं नाम द्रष्टुमिच्छामि ते रूपम् इति भगवतः यत्किञ्चित् रूपप्रदर्शने प्रार्थिते सति कृष्णः पश्य मे पार्थरूपाणि शतशोथसहस्रशः इति अनन्तानि रूपाणि प्रदर्शितानि सन्ति। अर्जुनः एकं रूपं प्रदर्शयतु इति प्रार्थितवान्, परन्तु कृष्णः अनन्तानि रूपाणि प्रदर्शितवान्। परन्तु तेषु अनन्तेषु रूपेषु ऐक्यमेव अस्ति, नेहना नास्ति किञ्चन। नाम अवतारेषु वा स्वस्य रूपेषु वा स्वस्य शरीर इन्द्रियादिषु वा भेदो नास्ति इति वयं जानीमः। तर्हि अनन्तत्वं कथं युज्यते देहेषु रूपेषु इति चेत् तत्र भेदप्रदर्शकः भेदप्रतिनिधिः भेदकार्यकारी विशेषः अवश्यं तत्र अस्ति इति हेतुना एव तत्र अनन्तत्वं युज्यते भगवद्रूपेषु इति विश्वरूपाध्याये विशेषस्य केवलम् आचार्योपज्ञस्य विषयस्य निरूपणं दृश्यते इत्यपि श्रीमदाचार्यः बहु सुष्ठु प्रतिपादनं करोति। एवम् अन्यत्रापि बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः इति एकः श्लोकः। अत्रापि बुद्धिः ज्ञानम् इति शब्दयोः प्रयोगः अस्ति। तौ शब्दौ पर्यायौ एव, यतः बुद्धिः नाम ज्ञानमेव खलु इत्येवं। परन्तु बुद्धिः अन्यः ज्ञानमन्यत् इति समर्थयति आचार्यः। कथं नाम बुद्धिर्बोधनिधित्वात् तदन्तःकरणमुच्यते। बोधनिधित्वरूपलिङ्गात् प्रवृत्तिनिमित्तात् बोधनिधित्वात् बुद्धिः नाम अन्तःकरणम् इत्यर्थः अवगन्तव्यः इति शब्दनिर्णयकोशं पुरस्कृत्य श्रीमदाचार्यः निर्णयं यच्छति। एवं तत्र तत्र बहुषु स्थलेषु एवमेव तेषां बहु सुन्दरं व्याख्यानं ददाति। अन्यत्रापि आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि इत्यस्ति। तत्र मरीचिर्मरुतामस्मि, मरीचिः नाम एकः महर्षिः इति आपाततः प्रतिभाति। मरुतां मध्ये मरीचिः कथं भवितुमर्हति? मरुत् नाम वायुः, तेषु मरीचिः कथं भवितुमर्हति इत्यस्य मनोज्ञा व्याख्या वर्तते। मरी नाम मेघः इत्यर्थः। तं चालयति इति मरीचिः नाम मेघान् यः चालयति वायुः तस्य मरीचिः इति नाम वर्तते। अतः तादृशस्य मरीचेः अन्तः मम विभूतिरस्ति इत्येवं विभूतियोगे बहुत्र एतादृशसंशयाः भवन्ति। तान् सर्वानपि मुक्तकण्ठं निवारयति अयम् आचार्यः। एवं गीताभाष्ये प्रमाणान्तरैः ये विषयाः उक्ताः तान् सर्वानपि स्पष्टयति अस्मिन् ग्रन्थे, ये अनुक्ताः तानपि स्पष्टयति अस्मिन् ग्रन्थे इत्येवं गीतातात्पर्यस्य महत्त्वं वयम् अवगन्तुं शक्नुमः। एवम् अन्योपि एकः विषयः अस्ति, प्रत्येकस्मिन्नपि अध्याये किमुच्यते इति। आपाततः एवं श्रीमदाचार्याणां प्रत्येकस्मिन्नपि ग्रन्थे आहत्य सम्पूर्णे ग्रन्थे यः विषयः प्रस्तूयते अग्रे सः सर्वोऽपि विषयः मङ्गलश्लोके एव निबध्यते। परन्तु गीतायाः विषये एवं नास्ति, यतः सर्वशास्त्रार्थसारः एकस्मिन्नेव श्लोके निबन्धनम् अकृत्वा तस्य प्रत्येकस्मिन् अध्याये आदौ उपोद्घातरूपेण एकैकस्मिन् वाक्ये अध्यायस्य सारमपि लिखति श्रीमदाचार्यः इत्यपि अस्य भाष्यस्य विशेषः वर्तते। एवं तृतीयः ग्रन्थः अपि अस्ति गीतायाः उपरि, महाभारततात्पर्यनिर्णयः इति। महाभारतस्य तात्पर्यं निर्णेतुमेव मध्वाचार्येण लिखितः ग्रन्थः अयं। तत्र 18 अध्यायानां सारमपि 18 श्लोकेषु संगृह्य रचितवान् श्रीमदाचार्यः। तेषां सर्वेषामपि पठने समयः नास्ति। एवं गीताभाष्यस्य उपरि प्रायः 18 व्याख्यानानि सन्ति। गीतातात्पर्यस्य उपरि तु प्रायः 30 व्याख्यानानि 30 व्याख्यानानि सन्ति। एवं भगवद्गीतायाः उपरि
गीताभाष्यम् आधारीकृत्य अन्येपि स्वतन्त्रग्रन्थाः सन्ति, तेषां संख्या तु 20 इति अत्र अवगन्तुं शक्नुमः। एवं गीताभाष्यादिषु ये च प्रमाणग्रन्थाः उल्लिखिताः 70 गीताभाष्ये, 5 गीतातात्पर्ये च उदाहृतवन्तः। अभिधानम्, अथर्वणश्रुतिः, अनभिम्लातश्रुतिः, आग्निवेश्यश्रुतिः इत्येवं रूपेण तैः याः श्रुतयः, ये च ग्रन्थाः तत्र प्रमाणत्वेन दत्ताः, तेषाम् उपलब्धिः एव इदानीं नास्ति। तदाधारीकृत्य बहवः वदन्ति स्वयं स्वमत्या एव यत्किञ्चित् लिखित्वा तत्र एकस्य ग्रन्थस्य नाम स्थापयन्ति श्रीमदाचार्याः इति केचन वदन्ति, परन्तु तत् समीचीनं नास्ति। यतः साधारणतया वयम् एवं चिन्तयितुं शक्नुमः, यदि आचार्याः एवं स्वीयमत्यनुसारं यत्किञ्चित् लिखित्वा तत्र एकं नाम दत्तवन्तः, तर्हि तेषां समये ये च पण्डिताः आसन् ते तूष्णीम् उपविष्टवन्तो वा तद्दृष्ट्वा? उपविशन्ति वा? नास्ति। यदि ते एवं कुर्वन्ति तर्हि वेदव्यासः एव स्वस्य ग्रन्थम् अस्तौ इति यद् श्रूयते तत् समीचीनं भवति वा? नास्ति एव। अतः श्रीमदाचार्याः स्वीयभाष्ये यानि प्रमाणवचनानि उदाहरन्ति तानि सर्वाण्यपि एकदा आसन्, परन्तु इदानीं नोपलभ्यन्ते इत्येव वक्तव्यम्। अनुपलभ्यमानवशादेव तेषाम् अस्तित्वमेव नास्ति इति ये वदन्ति तत् असमीचीनमेव इति उक्त्वा भाष्यानुसारम् इमां गीतां यदि पठामः तर्हि तस्य हृदयनिहितं गीतासारं सर्वमपि वयम् अवगन्तुं शक्नुमः। अतः सर्वैरपि अवश्यम् एतौ ग्रन्थौ पठनीयौ एव। तयोः संकलनेन, तयोः साहाय्येन गीतां यदि पश्यामः तदानीमेव गीतायाः स्वारस्यम् अवगच्छामः, तस्य विविधार्थत्वमपि वयम् अवगच्छामः इत्युक्त्वा मम वाग्व्यापारात् विरमामि। साधु प्रदीप कुमार, साधु सम्यक् प्रस्तुतीकृतं भवता अत्र तत्र भवतां मध्वाचार्याणां भाष्यम् उद्दिश्य यद् वक्तव्यं संक्षेपेण तत्सर्वम् अपि अत्र प्रस्तुतीकृतवान्। इदानीं वयं तु अत्र भाष्याणां विषये चर्चां कर्तुं न पारयामः, किन्तु समयः अतीतः वर्तते। सम्यक् अस्ति, किन्तु सर्वथा मम सूचना इयम् एव यत् इदानीं मया एकः विषयः अनुभूतः। किमित्युक्ते तिरुमलक्षेत्रे वयं यदा भ्रमामः चरामः तदा तत्र मैक्स् इत्यादिषु अल्पेन स्वरेण सर्वथा वेदो वा सङ्गीतं वा यत्किमपि श्रूयते तद् अनुभूतं मया। तत्र मम कण्ठस्रवः एव न श्रुतः। तथा मम सूचना इयं वर्तते यत् नीलकण्ठदीक्षितः इति कश्चन महान् कविः अवर्तत 18th सेञ्चुरी। सः वदति उच्चैरुद्घोष्य जयतव्यम् इति। इदानीन्तन युवानः भवन्तः सर्वे अपि आचार्याणां मतं यद्वर्तते, आचार्याणां सम्प्रदायं यद्वर्तते, आचार्यैः यद् बोधितं वर्तते भारतीयसम्प्रदायम् उद्दिश्य, तत् सम्प्रदायं यदि वयम् एवम् अल्पेन स्वरेण वदामः तर्हि जनाः आकृष्टाः न भवन्ति। तस्मात् उच्च तथा वाल्मीकिरामायणे उच्यते किल, वाल्मीकिर्मुनिसिंहस्य इति। शृण्वन् रामकथानादं को न याति परां गतिम्। तस्मात् इतः परम् उच्चैश्वरेण तत् जनानां चेतस्सु गन्तव्यम्।
तथा आम् महोदय। तथा उपदेशः किमर्थमिति चेत् इदानीं भवन्तः सर्वे युवानः शास्त्राणि पठन्ति अध्ययनं कुर्वन्ति इदानीं भवन्तः एव भवतां हस्तेषु एव वर्तते तस्मात् कारणात् ఎలా చెప్పాలి అంటే తెలుగు జానాతి కిలా తెలుగు తెలుగు అది ఎందుకంటే చాలా గట్టిగా జనాల్ని ఎందుకంటే సింహ నాదంలాగా ఉండాలి అలా ఉంటే గాని మనం చెప్పేటువంటి తత్వం లోకానికి చేరదు ओके साधुक्तं तत्र अनेके विषयाः अत्र मया लिखिताः वर्तन्ते तत्र एकैकस्य अध्यायस्य नामविषये भवता किमपि उक्तं तदपि अत्र लिखितवान् एवञ्च सर्वभारतार्थसङ्ग्रहः त्रैगुण्यविषये अनेके विषयाः अत्र मया लिखिताः किन्तु अत्र इदानीं समयः नास्ति तत्सर्वमपि प्रस्तोतुं कदाचित् भरद्वाजेन सह सम्भाषणं प्रतिदिनं प्रचलति तेन सह भाषिष्ये सम्यक् वर्तते शुभाशिषः सन्तोष महोदय कश्चन सन्देहः भरद्वाजः मित्रं किमपि पृच्छति पृच्छतु नाम इतः पूर्वं तत्र गीतातात्पर्यमिति गीताभाष्यमिति तत्र द्वौ ग्रन्थौ प्रस्तुतीकृतौ नाम एकमेव विषयं यदा द्विवारं यदा वदामः तदा पौनरुक्तिः आयाति परन्तु गीताभाष्यस्य अनन्तरमेव गीतातात्पर्यस्य कथनम् आगतमिति भवद्भिः प्रतिपादितम् तर्हि कुतः इति चेत् तत्र स्पष्टार्थम् इति तत्र समाधानमपि दत्तं किन्तु अत्र मम सन्देहस्तावत् यदि गीताभाष्य अनन्तरं यदि गीतातात्पर्यस्य आवश्यकता भवति तर्हि गीताभाष्य स्पष्टं नास्ति वा यदि स्पष्टं न भवति तर्हि तत् कथं प्रमाणं भवति इति कश्चन सन्देहः इदानीं ज्येष्ठानाम् एषा प्रक्रिया अस्ति आदौ वदन्ति नाम तेषां बुद्ध्यनुसारम् एतावद् अपेक्षते इति यत्किञ्चित् वदन्ति तदानीमपि जनाः यदि नावगच्छेयुः अनन्तरमेव तस्य विवरणं यच्छन्ति तद् इदानीमपि वयम् अनुभवामः तदर्थमेव आदौ गीताभाष्यं रचितवन्तः तस्य गाम्भीर्यवशात् जनाः नावगच्छन्ति इतोपि केचन विषयाः तत्र त्यक्ताः नाम ते न जानन्ति इति त्यक्ताः इति नास्ति न वक्तव्यमिति त्यक्ताः इति नास्ति ग्रन्थरचनासमये यत् स्वयमेव अवगच्छन्ति जनाः इति स्वयं विचिन्त्य त्यक्ताः विषयाः केचन सन्ति तान् विषयानपि अहं यदि वदामि तर्हि जनाः इतोपि उपकृताः भवन्ति इति धिया ज्येष्ठाः एवं कुर्वन्ति भरद्वाजः तत्तु जानाति केवलं प्रष्टव्यमिति पृष्टवान् अन्यः अपि सन्देहः वर्तते नाम बुद्धिः एव अन्तःकरणमिति प्रतिपादितम् परन्तु मनः एव अन्तःकरणमिति ग्रन्थान्तरेषु मध्वाचार्यैः एव प्रतिपादितं तर्हि बुद्धिः मनः मनसोः भेदः अस्ति वा ऐक्यं वर्तते भेदः अस्ति एव यतः मनसः भेदाः सन्ति नाम अन्तःकरणस्यैव पञ्चभेदाः सन्ति इति मध्वमतसङ्ग्रहश्लोके एवमस्ति तत्र यदि पश्यामः अन्तःकरणमेव अन्यत् मनः एव अन्यत् अतः मनः एव अन्तःकरणं न भवति धन्यवादः भवान् वदतु एतयोः द्वयोः भेदः कः तर्हि द्वयोः भेदः वर्तते प्रतिपादितं बुद्धिः नाम इत्युक्ते ज्ञानरूपं वर्तते बुद्धिः परन्तु मनः नाम इन्द्रियरूपं वर्तते अद्वैतिभिः एवं प्रतिपाद्यते नाम मनः एव इन्द्रियं विहाय वस्त्वाकारेण परिणमय तद् ज्ञानं जनयति इति एते प्रतिपादयन्ति अतः मनः इन्द्रियरूपं वर्तते बुद्धिः ज्ञानरूपं वर्तते इति मम मतिः अत एव तत्र बुद्धिर्ज्ञानम् असम्मोहः इति अस्ति बुद्धिज्ञानशब्दयोः पर्यायत्वम् आशङ्क्य तत्र ज्ञानं नाम अन्यदस्ति बुद्धिः नाम ज्ञानं न भवति परन्तु अन्तःकरणं भवति इति तत्र बुद्धिज्ञानशब्दयोः पर्यायत्वम् आशङ्क्य समाधितम् न तु बुद्धि अहंकार चित्त
इति पार्थसारथि क्लेशः महाशय अवगतः। वदतु हा। वदतु वदतु पार्थसारथि महोदय वदतु। मनोबुद्धि अहंकार चित्तानि नाहम् इति उक्तवन्तः शङ्करभगवत्पादाः। तस्मिन् सन्दर्भे मनसः उभयात्मकम् इन्द्रियं भवति। मनः कर्मेन्द्रियं भवति, मनः ज्ञानेन्द्रियमपि। ज्ञानेन्द्रियं भवति। द्वयोः Yes. इन्द्रियोः अन्तर्भावः भवति। तस्य बुद्धिः निश्चयात्मिका बुद्धिः। तत्र Yes. तेषामपि लक्षणानि सन्ति। Yes, yes. बुद्धेः लक्षणम् अन्यद् भवति, मनः इत्यस्य लक्षणम् अन्यद् भवति। अन्यद् भवति। आम्। ओके। मनः सङ्कल्पविकल्पात्मकं मनः। तर्हि भरद्वाजः किं वा वक्ष्यति इति न जाने। अस्तु अस्तु अस्तु।